श्री सीतारामचंद्राभ्यां नमः। अथ द्वात्रिंशः सर्गः। ततः शाखान्तरे लीनं दृष्ट्वा चलितमानसः वेष्टितार्जुनवस्त्रं तं विद्युत्सङ्घातपिङ्गलं साददर्श कविं तत्र प्रसृतं प्रियवादिनं पुल्लासोकोत्कराभाषं सप्तचामीकरेक्षणं साथ दृष्ट्वा हरिश्रेष्ठं विनीतवदवस्थितं मैथिली चिन्तयामास विस्मयं परमं गता। अहो भीममिदं सत्त्वं मानरस्य दुराशदं दुर्निरीक्षमिदं मत्वा पुनरेव मुमोहसा विललापविषं सीता करुणं भयमोहिता राम रामेति दुःखार्था लक्ष्मणेति च भामनी रुरोध सा भीता मन्दमन्दस्वरा सती सात दृष्ट्वा हरिवरं विनीतवधूपागतं मैथिली चिन्तयामास स्वप्नोऽयमिति भामनी सा वीक्षमाना पृथुभुग्नवक्त्रं शाखामृगेन्द्रस्य यथोक्तकारं ददर्शभिङ्गप्रवरं महारहं घातात्मजं बुद्धिमतां वरिष्ठं सातं समीक्षेव भीषं विपन्ना गता सुकल्पेव बभूव सीता चिरेण संज्ञां प्रतिलभ्य चैवं विचिन्तयामास विशालनेत्रा स्वप्नो ममायं विकृतोद्य दृष्टा शाखा मृगः शास्त्रगणे निषिद्धा स्वस्थस्तु रामाय सलक्ष्मणाय तथा पितुर्मे जनकस्य राज्ञः स्वप्नो हि नायं नहि मेऽस्ति निद्रा शोकेन दुःखेन च पीडिताया सुखं हि नास्ति यतो विहीना तेनेन्दुपूर्णप्रतिमाननेन रामेति रामेति सदैव बुद्ध्या विचिन्त्य वाचा ब्रुवति तमेव तस्यानुरूपं च कथां तदर्थामेवं प्रपश्यामि तथा शृणोमि अहं हि तस्याद्य मनोभवेन सम्पीडिता तद्गत सर्वभावा विचिन्तयन्ति सततं तमेव तथैव पश्यामि तथा शृणोमि मनोरथः स्यादिति चिन्तयामि तथापि बुद्ध्यापि वितर्कयामि किं कारणं तस्य हि नास्ति रूपं सुव्यक्तरूपस्य वदत्ययं मां नमोऽस्तु वाचस्पतये सभद्रिणे स्वयं भुवे चैवहुताशनाय अनेन चोक्तं यदिदं ममाग्रतो वनौकसा तच्च तथास्तु नान्यथा इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे द्वात्रिंशः सर्गः। श्री सीतारामचंद्रार्पणमस्तु। अथ त्रयस्त्रिंशः सर्गः। सोवतिर्यद्रुमा तस्माद्विद्रुमप्रतिमानना विनीतवेषा कृपणा प्रणिपत्योपसृत्य च तामब्रवीन् महातेजा हनुमान् मारुतात्मजा शिरस्यञ्जलिमादाय सीतां मधुरया गिरा कानुपद्मपलासाक्षी पृष्ठकौशेयवासिनी ध्रुमस्य शाखामालम्ब्य तिष्ठसि त्वमनिन्दिते किमर्थं तव नेत्राभ्यां वारिस्रवति शोकजं पुण्डरीकपलासाभ्यां विप्रकीर्ण्यबोधकं सुराणामसुराणां च नागगन्धर्वरक्षसां यक्षाणां किन्नराणां च का त्वं भवसि शोभने का त्वं भवसि रुद्राणां मरुतां गावरानने वसूनां गावरारोहे देवता प्रतिभासि मे किं नु चन्द्रमसा हीना पतिता विबुधालया रोहिणी ज्योतिषां श्रेष्ठा श्रेष्ठा सर्वगुणाधिका कोपाद्वा यदि वा मोहात् भर्तारमसि ते क्षणे वसिष्ठं कोपयित्वा तुं वासि कल्याण अरुन्धति को नु पुत्रा पिता भ्राता भर्ता वाते सुमध्यमे अस्माल्लोकादमुं लोकं गतं तमनुशोचसि रोदनादपि निःश्वासात् भूमि संस्पर्शनादपि न त्वां देवी महं मन्ये राज्ञः संज्ञावधारणात् रञ्जनानि हिते यानि लक्षणानि च लक्षये महिषी भूमिपालस्य राजकन्या च मे मता रावणेन जनस्थानात् बलात् प्रमथिता यदि सीता त्वमसि भद्रं ते तन्ममाचक्षुपृच्छता यथा हि तव वैदैन्यं रूपं चाप्यति मानुषं तपसा चान्वितो वेशस्त्वं राम महिषी ध्रुवं सा तस्य वचनं श्रुत्वा रामकीर्तन हर्षिता उवाच वाक्यं वैदेही हनुमन्तं ध्रुमाश्रितं पृथिव्यां राजसिंहानां मुख्यस्य विदितात्मनः स्नुखादश्रुतस्याहं शत्रुसैन्यप्रणाशिनः द्वैता जनकस्याहं वैदेहस्य महात्मनः सीतेति नाम्ना चोक्ताहं भार्या रामस्य धीमतः समाद्वादस्तत्राहं राघवस्य निवेशने भुञ्जानामानुषान् भोगान् सर्वकाम समृद्धिने ततस्त्रयोदशे वर्षे राज्ये चेक्ष्वाकुनन्दनम् अभिषेचयितुं राजा सोपाध्याय प्रचक्रमे तस्मिन् सम्प्रीयमाने तु राघवस्याभिषेचने कैकेयीनां भर्तारमिदं वचनमब्रवीत् न पिबेयं न खादेयं प्रत्यहं मम भोजनम् एष मे जीवितस्यान्तो रामो यद्यभिषिच्यते यत्तदुक्तं त्वया वाक्यं प्रीत्या निपतिशत्तमा तच्चेन्न वित्तं कार्यं वनं गच्छतु राघव स राजा सत्यवाग्देव्या वरदानमनुस्मरन् मुमोह वचनं श्रुत्वा कैकेय्या क्रोडमप्रियं ततस्तमस्तवीरो राजा सत्यधर्मे व्यवस्थितः ज्येष्ठं यशस्विनं पुत्रं रुदन् राज्यमयाच्यत मयाचत स पितुर्वचनं श्रीमान् अभिषेकात् परं प्रियं मनसा पूर्वमासाद्य वाचा प्रतिगृहीतवान् दद्यान्न प्रतिगृह्णया सत्यं ब्रूयान्न चानृतम् अपि जीवित हेतुर्हि रामः सत्यपराक्रमः स विहायोत्तरीयानि महार्हानि महायशा विसृज्य मनसा राज्यं जनन्ये मां समादिशत् शाहं तस्याग्रतस्तूर्णं प्रस्थिता वनचारिणी नहि मे तेन हीनाया वासः स्वर्गे रोचते प्रागेव तु महाभागः सौमित्रिर्मित्रनन्दनः पूर्वजस्यानुयात्रार्थे कुक्षीरैरलङ्कृतः ते वयं भर्तुरादेशं बहुमान्य दृढव्रता प्रविष्टाः स्म पुरा दृष्टं वनं गम्भीरदर्शनं वस्तु दण्डकारण्ये तस्याहं अमितौजसा रक्षसा भृता भारजा रावणेन दुरात्मना द्वौ मासौ तेन मे कालो जीवितानुग्रह कृता ऊर्ध्वं द्वाभ्यां त्वमासाभ्यां ततस्त्यक्षामि जीवितम् इत्यादि श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे 3 सर्गः। श्री सीतारामचंद्रार्पणमस्तु। चतुस्त्रिंशः सर्गः।
तस्यास्तद्वचनं श्रुत्वा हनुमान् हरिपुङ्गवा दुःखा विभूताया शान्तमुत्तरमब्रवीत् अहं रामस्य सन्देशा देवी दूतस्तवागतः वैदेही कुशली राम सत्वं कौशलमब्रवीत् जो ब्राह्ममस्त्रं वेदांश वेद विदाम्बरा सत्वं दासरथी रामो देवी कौशलमब्रवीत् लक्ष्मणस्य महातेजा भर्तुस्तेनुचरः प्रियः कृतवान् शोकसन्तप्तः शीर्षा ते विवादनं सातयो कुशलं देवी निशम्य नरसिंहयो प्रतिसंहृष्ट सर्वांगी हनुमंत मथा ब्रवीत् कल्याणी बत गाथेयं लौकिकी प्रतिभाति मां एति जीवन्तमानन्दो नरं वर्ष शतादपि तयोः समागमे तस्मिन् प्रीतिरुत्पादिताद्भुता परस्परेण चालापं विश्वस्तोतो प्रचक्रतु तस्यास्तद्वचनं श्रुत्वा हनुमान् मारुतात्मजः सीताया शोकतप्ताया समीपमुपचक्रमे यथा यथा समीपं स हनुमान् उपसर्पति तथा तथा रावणं सा तं सीता परिशङ्कते अहो धिक् धिक् कृतमिदं कथितं हि जदस्य मे रूपान्तरमुपागम्य स एवायं हि रावणः तामशोकस्य शाखं तु विमुक्ता शोककर्षिता तस्यामेवानवध्याङ्गी धरण्यां समुपाविशत् अवन्दत् महाबाहु सतस्तां जनकात्मजां माज सा चैनं भयसन्त्रस्ता भुजो नयनमुदीक्षत तं दृष्ट्वा द्वन्द्वन्दमानं च सीता शशिनिवारणा अब्रवीत् दीर्घमुच्छ्वस्य वानरं मधुरस्वरां मायां प्रविष्टो मायावी यदि त्वं रावणः स्वयम् उत्पादयसि मे भूयः सन्तापं तन्न शोभनं स्वं परित्यज्य रूपं च परिव्राजक रूपवान् जनस्थाने मया दृष्टस्त्वं स एव हि रावणः उपवासकृशां दीनां कामरूपनिशाचरः सन्तापयसि मां भूयः सन्तापं तन्न शोभनम् अथवा नैतदेवं हि यन्मया परिशङ्कितं मनसो हि मम प्रीतिरुत्पन्ना तव दर्शनात् यदि रामस्य दूतस्त्वम् आगतो भद्रमस्तु ते पृच्छामि त्वां हरिश्रेष्ठ प्रिया राम कथा हि मे गुणान् रामस्य कथय विप्रस्य गुणान् रामस्य कथय प्रियस्य मम वानरा चित्तं हरसि मे सौम्य नदीकूलं यथारय अहो स्वप्नस्य सुखतायामेव चिराहृतात् ग्रसितं नाम पश्यामि राघवेन वनौक्षं स्वप्नेऽपि यद्यहं वीरं राघवं सा लक्ष्मणं पश्येयं नावसीदेयं स्वप्नोऽपि मम मत्सरी नाहं स्वप्नमिमं मन्ये स्वप्ने दृष्ट्वा हिमानडं न शक्योऽभ्युदयः प्राप्तुं प्राप्तस्याभ्युदयो मम किं नु स्यात् चित्तमोहोऽयं भवेद्वात् गतिस्त्वयम् उन्मादजो विकारो वा स्यादयं मृगतृष्णिका अथवा नायम् उन्मादो मोहोऽप्युन्मादलक्षणः सम्बुद्ध्य चाहमात्मानम् इमं चापि वनौक्षम् इत्येवं बहुधा सीता सम्प्रधार्य बलाबलं रक्षसां कामरूप मेने तम राक्षसाधिपम एतां बुद्धिं तदा कृत्वा सीता सा तनुमध्यमा न प्रतिव्याजहाराथ वानरं जनकात्मजा भीताया निश्चितं बुद्ध्वा हनुमान् मारुतात्मजा स्तोत्रानुकूलैर्वचदैस्तदा तं सम्प्रहर्षयन् आदित्यैव तेजस्वी लोककान्तः शशि यथा राजा सर्वस्य लोकस्य देवो वैश्रवणो यथा विक्रमेणोपपन्नश्च यथा विष्णुर्महायशा सत्यवादी मधुर्वाग् देवो वाचस्पतिर्यथा रूपवान् शुभगः श्रीमान् कन्दर्पैव मूर्तिमान् स्थानक्रोधे प्रार्था च श्रेष्ठो लोके महारथः बहुच्छायामवष्टब्धो यस्य लोको महात्मनः अपक्रम्याश्रमपदान् मृगरूपेण राघवं शून्ये जेनापनीतासि तस्य द्रक्षसि तत्फलम् अचिराद रावणं संख्ये जो वधिष्यति वीरजवान् क्रोध प्रमुक्तेरिषुभिर्ज्वलद्भिरिव पावके तेनाहं प्रेषितो दूतत्वत्सकास्म्यहागतः तद्योगेन दुःखार्थः स्वत्वं कौशलमब्रवीत् लक्ष्मणश्च महातेजा सुमित्रानन्दवर्धनः अभिवाद्य महाबाहु स्वत्वं कौशलमब्रवीत् रामस्य च सखा देवी सुग्रीवो नाम वानरः राजा वानर मुख्यानां स्वत्वं कौशलमब्रवीत् नित्यं स्मरति ते रामः स सुग्रीवः स लक्ष्मणः दृष्ट्या जीवसि वैदेही राक्षसी वसुमागता न चिराद् रक्षसे रामं लक्ष्मणं च महारथं मध्ये वानरकोटीनां सुग्रीवं चामितौजसम् अहं सुग्रीवसचिवो हनुमान् नाम वानरः प्रविष्टो नगरीं लङ्कां लङ्घयित्वा महोदधिं कृत्वा मूर्धनि पदन्यासं रावणस्य दुरात्मनः त्वां द्रष्टुमुपयातुमहं समाश्रित्य पराक्रमं नाहमस्मि तथा देवी यथा माम् अवगच्छसि विशङ्का त्यजतामेषा सद्धत्वबलतो मम इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 34 सर्गः ओं श्री सीतारामचन्द्रार्पणमस्तु अथ 35 सर्गः त्वां तु रामकथां श्रुत्वा वैदेही वानरर्षभात् उवाच वचनं सान्त्वमिदं मधुरया गिरा क्वते रामेण संसर्गः कथं जानासि लक्ष्मणं वानराणां नराणां च कथमासीत् समागमः यानि रामस्य चिह्नानि लक्ष्मणस्य च वानरः तानि भूया समाचक्ष्वा नामं शोकः समाविशेत् कीदृशं तस्य संस्थानं रूपं तस्य च कीदृशं कथं ऊरु कथं बाहु लक्ष्मणस्य च संसमये एव मुक्तः सुवैदेह्या हनुमान् मारुतात्मजः ततो रामं यथा तत्त्वमाख्यातुमुपचक्रमे जानन्ति वद्दृष्ट्या मां वैदेही परिपृच्छसि भर्तु कमलपत्राक्षि संस्थानं लक्ष्मणस्य च यानि रामस्य चिह्नानि लक्ष्मणस्य च जानि वै लक्षितानि विशालाक्षि वर्तः शृणुतानि मे रामः कमलपत्राक्ष पूर्णचन्द्रनिभानन रूपदाक्षिण्य सम्पन्नः प्रसूतो जनकात्मजे तेजसादित्य संकाशः क्षमया पृथ्वी क्षमा बृहस्पति समो बुद्ध्या यशसा वासभूपमः रक्षिता जीवलोकस्य स्वजनस्य च रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तप रामो भीतानि लोकस्य चातुर्वर्णस्य रक्षिता मर्यादानां च लोकस्य कर्ताकारिता च स अर्चिस्मान् अर्चितोत्यर्थं ब्रह्मचर्य व्रते स्थितः साधूनाम् उपकारज्ञः प्रचारज्ञश्च कर्मणां
राजनीत्यां विनीतस्य ब्राह्मणानाम् उपासक ज्ञानवान् शीलसम्पन्नो विनीतस्य परन्तप यजुर्वेद विनीतस्य वेदविद्भिः सुपूजिता धनुर्वेदे च वेदांगेषु च निष्ठिता विपुलांशो महाबाहु कम्बुग्रीवः सुभाननः गूढजत्रो सुताम्राक्षो रामो रामजनैश्रुता द्वन्द्वभीष्वन्निर्घोषः स्निग्धवर्णः प्रतापवान् समस्त सुविभक्तांगो वर्णं श्यामं समाश्रितः त्रिस्तरस्त्रे प्रलम्बश्च त्रिश्रमस्त्रेषु चोन्नतः त्रिताम्रस्त्रेषु त्रिषु च स्निग्धो गम्भीरस्त्रेषु नित्यशः त्रिबलिमांस्त्यवनतश्चतुर्व्यङ्ग्यस्त्रिशीर्षवान् चतुष्कलश्चतुर्लेखश्चतुष्केशपुश्चतुःसमः चतुर्दशसमद्वन्द्रश्चतुर्दंष्ट्रश्चतुर्गतिः महोष्टहनुनासश्च पञ्चस्निग्धोष्टवंशवान् 10 पद्मो 10 बृहत्त्रिभिर्व्याप्तो द्विशुक्लवान् षडुन्नतो नवतनुस्त्रिभिर्व्याप्नोति राघवः सत्यधर्मरतः श्रीमान् संग्रहानुग्रहे रतः देशकाल विभागज्ञ सर्वलोकप्रियं वदा भ्राता चासि च वै मात्रा सौमित्रिरमितप्रभः अनुरागेन रूपेण गुणिश्चापि तथाविध स सुवर्णच्छभि श्रीमान् रामः श्यामो महायशा ता उभो नरसार्दूलो त्वद्दर्शन कृतोत्सवो विचिन्वन्तो महिं कृष्णामस्माभिः स सङ्गतौ त्वामेव मार्गमानौ तो विचरन्तो वसुन्धरां ददर्शतुर्मृगपतिं पूर्वजेनावरोपितं ऋष्यमुखस्य मूले तु बहुपादवसङ्कुले भ्रातुर्भयात्मासीनं सुग्रीवं प्रियदर्शनं वयं च हरिराजं तं सुग्रीवं सत्यसङ्गरं परिचर्यामहे राज्यातुर्भजेनावरोपितं ततस्तौ चीरवष्णो धनुप्रवर पाणिनो ऋष्यमुखस्य शैलस्य रम्यं देशमुपागतौ सतौ दृष्ट्वा नरव्याघ्रो धन्विनो वानरसभ अभिप्लुतो गिरस्तस्य शिखरं भय मोहिता ततः स शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः तयोः समीपं मामेव प्रेषयामास सत्वरं तावहं पुरुषव्याघ्रो सुग्रीववचनात् प्रभुरूपलक्षं सम्पन्नो कृताञ्जलिरुपस्थितः तो परिज्ञात तत्त्वार्थो मया प्रीतिसमन्वितो पृष्ठमारोप्य तं देशं प्रापितो पुरुषार्षभो निवेदितो च तत्त्वेन सुग्रीवाय महात्मने तयोरन्योन्यसम्भाषात् धृतं प्रीतिरजायत तत्र तौ कीर्तिसम्पन्नो हरीश्वर नरेश्वरो परस्परकृताश्वासो कथया पूर्ववृत्तया तं ततः सान्त्वयामास सुग्रीवं लक्ष्मणाग्रजः स्त्रीहेतोर्बालिना भ्रात्रा निरस्तं पुरुतेजसा ततस्त्वन्नाशजं शोकम् रामस्याक्लिष्टकर्मणा लक्ष्मणो वानरेन्द्राय सुग्रीवाय निवेदयत् स श्रुत्वा वानरेन्द्रस्तु लक्ष्मणेनेदितं वचः तदासीन्निष्प्रभूत्यर्थं गृहग्रस्तैवांशुमान् ततस्त्वद्गात्रशोभिनी रक्षसा ह्रियमानया यान्याभरणजालानि पातितानि महितले तानि सर्वाणि रामाय हनीय हरियुत्पा संहृष्टा दर्शयामासुर्गतिं तु न विदुस्तव तानि रामाय दत्तानि मयवोपहृतानि च स्वनवन्त्यवकीर्णानि तस्मिन् व्याच्येतसि तान्यङ्के दर्शनीयानि कृत्वा बहुविधं तदा तेन देवप्रकाशेन देवेन परिदेवितं तपस्यतस्तानि रुद्धस्तां यतश्च पुनः पुनः प्रादीपयद्दासरथेस्तदा शोकोतासनं साहितं च चिरं तेन दुःखार्तेन महात्मना ममापि विविधैर्वाक्ये कृच्छादुत्थापितः पुनः तानि दृष्ट्वा महार्हानि दर्शयित्वा मुहुर्मुहुः राघवः स सौमित्रे सुग्रीवे सन्न्यवेशयत् स तवा दर्शनादार्धे राघवः परितप्यते महता ज्वलता नित्यम् अग्निनेवाग्निपर्वतः त्वत्कृते तमनिद्रा च शोकश्चिन्ता च राघवं तापयन्ति महात्मानमग्न्यागारमिवाग्नयः तवा दर्शन शोकेन राघवः परिचाल्यते महता भूमिकम्पेन महानिविशिलोच्चया काननानि सुरम्यानि नदीप्रस्रवणानि च चरणनरतिमाप्नोति त्वामुपश्यन् नृपात्मजे स त्वां मनुजशार्दूलः क्षिप्रं प्राप्स्यति राघवः समित्रबान्धवं हत्वा रावणं जनकात्मजे सहितो रामसुग्रीवाभावाकृतां तदा समयं बालिनं हन्तुं तव चान्वेषणं प्रति ततस्ताभ्यां कुमाराभ्यां वीराभ्यां स हरीश्वरः किष्किन्धां समुपागम्य बालियुद्धे निपातितः ततो निहत्य तरसा रामगवालिनमाहवे सर्वाक्ष हरिसंघानां सुग्रीवमकरोत्पत्तिं राम सुग्रीवयोरैक्यं दिव्येवं समजायत हनुमन्तं च मां विद्धि तयोर्दूतमुपागतं स्वं राज्यं प्राप्य सुग्रीवः स्वानानीय महाकपिं तदर्थं प्रेषयामास दिशो 10 महाबलान् आदिष्टा वानरेन्द्रेण सुग्रीवेन महोजसा अद्रिराजप्रतिकाशा सर्वतः प्रस्थिता महिं ततस्य मार्गमाणा वै सुग्रीववचनात् पुराचरन्ति वसुधां कृष्णां वयमन्ये च वानरा अंगदो नाम लक्ष्मीवान् बाली सूनुर्महाबलः प्रस्थितः कपिशार्दूलः स्त्रीभागबलसंयुतः बलसंवृतः तेषां नो विप्रनष्टानां विन्ध्ये पर्वतसप्तमे भृशं शोकपरीतानां होरात्रगणागताः ते वयं कार्जनैरास्यात् कालस्यातिक्रमेण च भयाच्च कपिराजस्य प्राणं त्यक्तुम् उपस्थिताः विचित्य गिरिदुर्गानि नदीप्रस्रवणानि च अनासाद्य पदं देव्या प्राणं त्यक्तुं व्यवस्थिताः ततस्तस्य गिरेर्मूर्ध्नि वयं प्रायमुपास्महे दृष्ट्वा प्रायोगविष्टान् स सर्वान् वानरपुङ्गवान् भृशं शोकार्णवे मग्ना पर्यदेवयदङ्गदः तवनाशं च वैदेही बालिनश्च तथा वधं प्रायोपवेशमस्माकं मरणं च जटायुषा तेषां न स्वामी सन्देशां निराशानां मुमूर्षतां कार्यहेतोरिहायातः स्वप्निर्वीर्यवान् महान् गृध्रराजस्य सोदर्य सम्पातिर्नाम गृध्रराट्
श्रुत्वा भ्रातृवधं कोपादिदं वचनमब्रवीति अभियानकेन मे भ्राता हतः क्वच निपातितः एतदाख्यातुमिच्छामि भवद्भिर्मानरोत्तमा अंगदो कथयत् तस्य जनस्थाने महद्वधम् राक्षसा भीमरूपेण त्वामुद्दिश्य यथार्थतः जटायुस्तु वधं श्रुत्वा दुःखितः स्वरुणात्मज त्वामाहस बरारोहे वसन्तीं रावणालये तस्य तद्वचनं श्रुत्वा सम्पाते प्रीतिवर्धनम् अंगदप्रमुखा सर्वे तथा प्रस्थापिता वयं विन्ध्यादुत्थाय सम्प्राप्ता सागरस्यान्तमुत्तमं त्वद्दर्शने कृतोत्साहा हृष्टापुष्टा प्लवङ्गमा अंगदप्रमुखा सर्वे बेलोपान्तमुपागता चिन्तां जग्मु पुनर्भीमां त्वद्दर्शन समुत्सुकाः अथाहं हरिसैन्यस्य सागरं दृश्यसीदत व्यभूय भयं तीव्रं योजनानां शतं प्लुता लङ्का चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टस्त्वं च शोकनिपीडिता एतत्ते सर्वमाख्यातं यथावृत्तमनिन्दिते अभिभाषस्व मां देवी दूतोदासरथेरहं तन्मां राम कृतोद्योगं तन्निमित्तमिहागतं सुग्रीव सचिवं देवी बुद्ध्यस्व पवनात्मजं कुशली तब काकुत्स सर्वशस्त्रभितां वरः गुरोराराधने युक्तो लक्ष्मणः शुभलक्षणः तस्य वीर्यवतो देवी भर्तुस्तभिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनादिह मयेम सहायेन चर्ता कामरूपिणा दक्षिणादिगनुक्रान्ता त्वन्मार्गवृत्तियेषिणा दृष्ट्याहं हरिसैन्यानां त्वन्नाशमनुशोचताम् अपनेष्यामि सन्तापं तवादिगं शासनाद्दृष्ट्या हि न मम व्यर्थं सागरस्येह लङ्घनं प्राप्स्याम्यहमिदं देवी त्वद्दर्शनकृतं यशः राघवस्य महावीर्यः क्षिप्रं त्वामभिपत्स्यते सपुत्रबान्धवं हत्वा रावणं राक्षसाधिपं माल्यवानां वैदेहीगिरीणामुत्तमो गिरि ततो गच्छति गोकर्णं पर्वतं केसरी हरि स च देवर्षिभिर्दृष्टा पितामहं महाकवि तीर्थे नदीपते पुण्ये संवसाधनमुद्धरन् यस्याहं हरिणक्षेत्रे जातो वा तेन मैथिली हनुमान् इति विख्यातो लोके स्वेनैव कर्मणा विश्वासार्थं तु वैदेही भर्तुरुक्ता मया गुणा अचिरात् त्वामितो देवी राघवो नयिता ध्रुवम् एवं विश्वासिता सीता हेतुभिः शोककर्षिता उपन्नेरभिज्ञानेर्दूतं तमधिगच्छति अतुलं च गता हर्षं प्रहर्षेण तु जानकी नेत्राभ्यां वक्त्रपक्ष्माभ्यां मुमुचानन्दजं जलं चारु तद्वदनं तस्यास्ताम्रशुक्लायते क्षणमशोभत विशालाख्या राहुमुक्तिवोडुराट् हनुमन्तं कपिं व्यक्तं मन्यते नान्यथेति साथोवाच हनुमांस्ताम् उत्तरं प्रियदर्शनाम् एतत्ते सर्वमाख्यातं समाश्वसीः मैथिली किं करोमि कथं वा ते रोचते प्रतियाम्यहं हते सुरे संजति संवसाधने कपिप्रवीरेण महर्षि चोदनात् ततोऽस्मि वायुप्रभवो हि मैथिली प्रभावतस्तत्प्रतिमश्च वानरः इत्यार्षः श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 35 सर्गः। ओं श्री सीता ससीतरामचन्द्रार्पणम् अस्तु। ओं श्री सीतारामचन्द्रार्पणम् अस्तु। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद पुरुषोत्तम। जय हनुमान जी, जय हनुमान शंकर।